ॐ श्री गणेशाय नमः। अथ श्री पंचमुखी हनुमत् कवचम् विनियोगः। ॐ अस्य श्री पंचमुखी हनुमत् कवचस्तोत्रस्य श्रीरामचन्द्र ऋषिः, अनुष्टुप् छन्दः, श्रीरामचन्द्रो देवता, सीता इति बीजं, हनुमानिति शक्तिः, हनुमत्प्रीत्यर्थे जपे विनियोगः। अथ ध्यानम्। वन्दे वानर नारसिंह खगराट क्रोडाश्ववक्त्रान्वितं दिव्यालङ्करणं त्रिपञ्चनयनं देदीप्यमानं रुचां हस्ताब्जैरसिखेटपुस्तकसुधा कुम्भाङ्कुशाद्रिंहलं खट्वाङ्गं फणिभूरुहं दशभुजं सर्वारिवीरापहं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जं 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदम्। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे। दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुणसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुणसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय। पंचमुखी वीर हनुमते मम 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 सकल विषहराय स्वाहा। ओम उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकंठाय पंचमुखी हनुमते स्वाहा। ओम अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुन सखाय सीताशोक निवारणाय लक्ष्मण प्राणरक्षकाय कपिसैन्य प्रकाशाय दशग्रीवाभिमान दहनाय श्रीरामचंद्रवर प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय पंचमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्र प्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुन सखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्त समुद्रांतराललंघिताय पिंगलनयनायामित विक्रमाय सूर्यबिंब फल सेवाधिष्ठित पराक्रमाय संजीवन्या अंगद लक्ष्मण महाकपि सैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सहित रामचंद्रवर प्रसादाय षट प्रयोगागम पंचमुखी हनुमान मंत्र जपे विनियोगः। ओम हरिमर्कट मर्कटाय स्वाहा। ओम हरिमर्कट मर्कटाय वं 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 वषट् स्वाहा। ओम हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ओम हरिमर्कट मर्कटाय खं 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 मारणाय स्वाहा। ओम हरिमर्कट मर्कटाय ठं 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 स्तंभनाय स्वाहा। ओम हरिमर्कट मर्कटाय डं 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 आकर्षणाय सकल संपत्कराय पंचमुखी वीर हनुमते स्वाहा। ओम ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयंत्रतंत्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रु संहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकंठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुन सखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय। सकलशत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठेन्नित्यं त्रैलोक्यज्ञानदर्शनम्। एकादशं पठेन्नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं। तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अञ्जनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुनसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीतासहित रामचंद्रवर प्रसादाय षट्प्रयोगागम पंचमुखी हनुमान मंत्र जपे विनियोगः। ओम हरिमर्कट मर्कटाय स्वाहा। ओम हरिमर्कट मर्कटाय वं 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 वषट् स्वाहा। ओम हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ओम हरिमर्कट मर्कटाय खं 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 मारणाय स्वाहा। ओम हरिमर्कट मर्कटाय ठं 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 स्तंभनाय स्वाहा। ओम हरिमर्कट मर्कटाय डं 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 आकर्षणाय सकल संपत्कराय पंचमुखी वीर हनुमते स्वाहा। ओम ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयंत्रतंत्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकंठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुणसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत् एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्र प्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामित विक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तंभनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नरसिंहाय नीलकण्ठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुणसखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूतप्रेतपिशाच ब्रह्मराक्षस शाकिनी डाकिनी अंतरिक्षगृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकलशत्रुसंहरणाय पंचमुखी हनुमद्वरप्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुनसखाय कोलाहलसकलब्रह्माण्डविश्वरूपाय सप्तसमुद्रान्तराललङ्घिताय पिङ्गलनयनायामितविक्रमाय सूर्यबिम्बफलसेवाधिष्ठितपराक्रमाय सञ्जीवन्या अङ्गदलक्ष्मणमहाकपिसैन्यप्राणदात्रे दशग्रीवविध्वंसनाय रामेष्टाय सीतासहितरामचन्द्रवरप्रसादाय षट्प्रयोगागमपञ्चमुखी हनुमन्मन्त्रजपे विनियोगः। ॐ हरिमर्कटमर्कटाय स्वाहा। ॐ हरिमर्कटमर्कटाय वं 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 वषट् स्वाहा। ॐ हरिमर्कटमर्कटाय फं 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 फट् स्वाहा। ॐ हरिमर्कटमर्कटाय खं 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 मारणाय स्वाहा। ॐ हरिमर्कटमर्कटाय ठं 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 स्तम्भनाय स्वाहा। ॐ हरिमर्कटमर्कटाय डं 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 आकर्षणाय सकलसम्पत्कराय पंचमुखी वीर हनुमते स्वाहा। ॐ ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयन्त्रतन्त्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय। पंचमुखी वीर हनुमते मम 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 सकल विषहराय स्वाहा। ओम उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकंठाय पंचमुखी हनुमते स्वाहा। ओम अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुन सखाय सीताशोक निवारणाय लक्ष्मण प्राणरक्षकाय कपिसैन्य प्रकाशाय दशग्रीवाभिमान दहनाय श्रीरामचंद्रवर प्रसादकाय महावीर्याय प्रथम ब्रह्मांड नायकाय पंचमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय सकल शत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्र प्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियं। श्रीरामदूताय आञ्जनेयाय वायुपुत्राय महाबलाय सीताशोकनिवारणाय महाबलप्रचण्डाय लङ्कापुरी दहनाय फाल्गुन सखाय कोलाहल सकल ब्रह्मांड विश्वरूपाय सप्त समुद्रांतराललंघिताय पिंगलनयनायामित विक्रमाय सूर्यबिंब फल सेवाधिष्ठित पराक्रमाय संजीवन्या अंगद लक्ष्मण महाकपि सैन्य प्राणदात्रे दशग्रीव विध्वंसनाय रामेष्टाय सीता सहित रामचंद्रवर प्रसादाय षट्प्रयोगागम पंचमुखी हनुमन मंत्र जपे विनियोगः। ओम हरिमर्कट मर्कटाय स्वाहा। ओम हरिमर्कट मर्कटाय वं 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 वषट् स्वाहा। ओम हरिमर्कट मर्कटाय फं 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 फट् स्वाहा। ओम हरिमर्कट मर्कटाय खं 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 मारणाय स्वाहा। ओम हरिमर्कट मर्कटाय ठं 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 स्तंभनाय स्वाहा। ओम हरिमर्कट मर्कटाय डं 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 आकर्षणाय सकल संपत्कराय पंचमुखी वीर हनुमते स्वाहा। ओम ढं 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 कूर्ममूर्तये पंचमुखी हनुमते पारयंत्रतंत्रोच्चाटनाय स्वाहा। कं खं गं घं ङं चं छं जं झं यं टं ठं डं ढं णं तं थं दं धं नं पं फं बं भं मं यं रं लं वं शं सं शं हं शं स्वाहा इति दिग्बन्धः। ॐ पूर्वकपिमुखाय पंचमुखी हनुमते ठं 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 सकलशत्रुसंहरणाय स्वाहा। ॐ दक्षिणमुखाय पंचमुखी हनुमते करालवदनाय नरसिंहाय ह्रां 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 सकलभूतप्रेतदमनाय स्वाहा। ॐ पश्चिममुखाय गरुडासनाय पंचमुखी वीर हनुमते मम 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 सकलविषहराय स्वाहा। ॐ उत्तरमुखे आदिवराहाय लं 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 नृसिंहाय नीलकंठाय पंचमुखी हनुमते स्वाहा। ॐ अंजनासुताय वायुपुत्राय महाबलाय रामेष्टफाल्गुन सखाय सीताशोकनिवारणाय लक्ष्मणप्राणरक्षकाय कपिसैन्यप्रकाशाय दशग्रीवाभिमानदहनाय श्रीरामचन्द्रवरप्रसादकाय महावीर्याय प्रथमब्रह्माण्डनायकाय पंचमुखी हनुमते भूत प्रेत पिशाच ब्रह्म राक्षस शाकिनी डाकिनी अंतरिक्ष गृह परयंत्र परतंत्र सर्वग्रहोच्चाटनाय। सकलशत्रु संहरणाय पंचमुखी हनुमद्वर प्रसादाय सर्वरक्षकाय जम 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 स्वाहा। पठित्वेदं तु कवचं महान्तं कवचं पठेत्। एकवारं पठे नित्यं सर्वशत्रुनिवारणं, द्विवारं तु पठे नित्यं पुत्रपौत्रप्रवर्धनं, त्रिवारं पठते नित्यं सर्वसम्पत्करं परं, चतुर्वारं पठे नित्यं सर्वमर्त्यवशङ्करं, पञ्चवारं पठे नित्यं सर्वरोगनिवारणं, षड्वारं तु पठे नित्यं सर्वदेववशीकरं, सप्तवारं पठे नित्यं सर्वकामार्थसिद्धिदम्, अष्टवारं पठे नित्यं सर्वसौभाग्यदायकं, नववारं पठे नित्यं सर्वैश्वर्यप्रदायकं, दशवारं पठे नित्यं त्रैलोक्यज्ञानदर्शनम्, एकादशं पठे नित्यं सर्वसिद्धिं लभेन्नरः। कवचं स्मृतिमात्रेण महालक्ष्मी फलप्रदं, तस्माच्च प्रयता भाव्यं कार्यं हनुमतः प्रियम्।